श्रीगणेशशारदा गुरुभ्यो नमः। हरः ॐ। अथ नारायणसूक्तम्। ॐ धाता पुरस्ताद्यमुदा जहर शक्रः प्रविद्वां प्रतिशच्छतस्रः तमेवं विद्वानमृत इह भवते नान्यः पन्थायनाय विद्यते। सहस्रशीर्षं देवं विश्वाक्षं विश्वशम्भवं विश्वं नारायणं देवमक्षरं परमं पदं विश्वतः परमां नित्यं विश्वं नारायणं हरिं विश्वमेवेदं पुरुषस्तद्विश्वमुपसेवते पतिं विश्वस्यात्मेश्वरगुं शाश्वतगुं शिवमच्युतं नारायणं महाज्ञेयं विश्वात्मानं परायणं नारायणपरो ज्योतिरात्मा नारायणः परः नारायणपरं ब्रह्मतत्त्वं नारायणः परः नारायणपरो ध्याता ध्यानं नारायणः परः यच्च किञ्चित् जगत् सर्वं दृश्यते श्रूयतेऽपि वा अन्तर्बहिश्च तत्सर्वं व्याप्य नारायणस्थितः अनन्तमव्ययं कविगुं समुद्रेऽन्तो विश्वशम्भवम् पद्मकोशप्रदेकाशकं हृदयं चाप्यधोमुखम् अधो निष्ठ्याव्यतस्यान्ते नाभ्यामुपरितिष्ठते ज्वालमालाकुलं भाति विश्वस्यायतनं महता सन्ततगं शिलाभिस्त्वलं भक्त्या कोशसन्निभं तस्यान्ते सुचिरगुं सूक्ष्मं तस्मिन् सर्वं प्रतिष्ठितम् तस्य मध्ये महानग्निर्विश्वारचरविश्वतो मुखः सोऽग्रभग्विभजन् तिष्ठन्नाहारमजरः कविः त्रियगोर्ध्वमधस्यायिरश्मयस्तस्य सन्तता सन्तापयति स्वं देहमापादतलमस्तकः तस्य मध्ये वह्निशिखा अणीयोर्ध्वा व्यवस्थितः नीलतो यदमध्यस्थादिद्युल्लेखे विभास्वरा नेवारशोकवत्तन्वे प्रेताभास्वत्यनुपमा तस्या शिखाया मध्ये परमात्मा व्यवस्थितः स ब्रह्म स शिवः स हरिः सेन्द्रः सोऽक्षरः परमस्वराट् ऋतगुं सत्यं परं ब्रह्मपुरुषं कृष्णपिङ्गलम् ऊर्ध्वरेतुं विरूपाक्षं विश्वरूपाय वै नमो नमः। नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात्। ॐ सहना भवतु सहनो भुनक्तु सह वीर्यो करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्तिः शान्तिः शान्तिः। लक्ष्मी समेत वेंकटेश्वर भगवान के जय।